षष्ठे संवत्सराणां मध्ये शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायां अस्यां शुभतिथौ मम భక్తులందరూ కూడా ముందుగా మీ యొక్క గోత్రాన్ని స్మరించుకోండి. మీ నక్షత్రము, మీ రాశి, మీ నామధేయాన్ని స్మరించుకోండి. మీ ధర్మపత్ని పేరు, కుటుంబ సభ్యుల పేర్లను మనసులో స్మరించుకొని స్వామివారిని చక్కగా ప్రార్థన చేసుకోండి. नामधेयस्य सहकुटुंबानां क्षेमस्थैर्य विजयवीर्य अभय आयुरारोग्य ऐश्वर्य धर्मार्थ काममोक्ष चतुर्विध पुरुषार्थ फलसिद्ध्यर्थं सत्संतान सौभाग्य सिद्ध्यर्थं श्रीनिवास करुणाकटाक्ष वीक्षण परिपूर्ण फलसिद्ध्यर्थं राजद्वारे राजमुखे सर्वकार्य अनुकूल्य सिद्ध्यर्थं लोकक्षेमार्थं अस्य देवदेवस्य भगवतो नारायणस्य श्रियःपतेः पुरुषोत्तमस्य श्रीभूमिनीला समेतस्य श्रीमत् अखिलांड कोटि ब्रह्मांड नायकस्य एतत् शेषाचल निवासिनः श्री श्रीनिवास स्वामिनः प्रीत्यर्थं लोक कल्याणार्थं श्री वैखानस दिव्य भगवत शास्त्रोक्त मार्गेण कल्याणोत्सवम् आचार्य मुखेन अहं कारयिष्ये सर्वं श्रीनिवासार्पणमस्तु। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्वृतवक्त्राद्य पारिषद्य वरश्यतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये श्रीलक्ष्मीवल्लभारम्भां विखनो मुनिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां श्रौतस्मार्तादिकं कर्म निखिलं येन सूत्रितं तस्मै समस्तवेदार्थविदे विकनसे नमः। प्राणानागम्य
श्री भगवदाज्ञया भगवत्कैंकर्य रूपं श्रीमन्नारायण प्रीत्यर्थम् अस्य देवदेवस्य भगवतो नारायणस्य श्रेयपदे पुरुषोत्तमस्य श्रीभौमलीला समेतस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य एतत् शेषाचलनिवासिनः श्री श्रीनिवासस्वामिनः प्रीत्यर्थं लोककल्याणार्थं श्रीवैखानस भगवच्चास्त्रोक्तमार्गेण क्रियमाण वैवाहिक महोत्सवकर्मणि अस्मिन् दिने क्रियमाण अंकुरारोपण बीजावापन रक्षाबंधन अग्निप्रणयन मांगल्य पूजा प्रधान प्रवेश लाजहोमादि समस्त कर्मसु स्तंडिल परिधि परिस्तरणादि सर्वोपकरण द्रव्य शुद्ध्यर्थम मृद्यर्थम शांत्यर्थम अभ्युदयार्थं च सद्भिर्महाजनी सह सुपन्याः कर्म करिष्यन् आदौ निर्विघ्नेन प्रसमाप्त्यर्थं विश्वक्सेनाराधनं करिष्ये तदङ्गकर्काराधनं करिष्ये ओं धारास सप्त सुषमानसेस सरस्सरित्सु परिपूरितेषु अपो विग्रहन् प्रतिपादयिष्ये गृणोमि दत्ताकं सिचिरकं शर्मा इदमाप शिवा शुभतमा शान्ता शान्ततमा शुभा शुभतमा पूता पूततमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृता अमृतरसाः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः अस्मिन् करके ओं एते शतं वृणगे सहस्रं यज्ञा पाशावितता पुरोत्रा तेभ्यो न इन्द्रस्य वितोत विष्णुर्विश्वे देवा अमुञ्चन्त भरतस्वस्य ओं भूर्भुवस्वः वरुणमावाहयामि प्रचेतसमावाहयामि रक्ताम्बरधरमावाहयामि यादस्पतिमावाहयामि वरुणाय नमः पुष्पेनासनं परिकल्पयामि पाद्यमर्घमाचरणं समर्पयामि एते स्नानप्लोतवस्त्रोत्तरीयाभरणोपवीतपुष्पगन्धधूपदीपनैवेद्यताम्बूलादे सर्वोपचाराः वरुणाय नमः भगवान् सर्वात्मकः सुप्रीतः सुप्रसन्ना वरदा भवन्तु अस्मिन् कर्मणि निर्विघ्नेन प्रसमाप्त्यर्थं विश्वक्सेनाराधनं करिष्ये ओं विश्वक्सेनं चतुर्बाहुं शङ्खचक्रसमन्वितं सिंहासने समासीनं पीतवासोऽग्निवर्णकं श्रीवत्सं ब्रह्मसूत्रं च कौस्तुभं च विनैवतं जयापतिं शृङ्गकेतुं सुपुष्परथवाहनं पूर्वाषाढोद्भवं देवं दक्षिणामुखमर्चयेत् ओं आग्नेयो यस्माद्यजामहे त्वविश्वेशदात्मं महितो न सम्भो वैराजन्ते सोहतन्निदत्तां वैशामदेशोपदानामनादिः यामेशस्तां दनितां ददातो पद्माकारमण्डले ओं भूर्भुवस्वः विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि नित्यानपायनमावाहयामि तद्दक्षिणे सूत्रवतेमावाहयामि वामे जयामावाहयामि सूत्रवते जया सहित श्री विश्वक्सेनाय नमः पुष्पेनासनं परिकल्पयामि पाद्यमर्घमाचमनीयं समर्पयामि एते स्नानप्लोतवस्त्रोत्तरीयाभरणोपवीतपुष्पगन्धधूपदीप नैवेद्यताम्बूलादि सर्वोपचाराः सहित श्री विश्वक्सेनाय नमः भगवान् सर्वात्मकः सुप्रीतः सुप्रसन्ना वरदा भवन्तु सुपुण्याहं करोमि कुरुष्व स्वस्ति सुप्रोक्षितमस्तु अस्तु प्रजापते प्रियतां प्रियतां प्रजापतेः शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्त्वाधितयः शुभानि वर्धन्तां वर्धतां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्त्वाधितयः शुभानि वर्धन्तां वर्धतां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्त्वाधितयः शुभानि वर्धन्तां वर्धतां शुभानि अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तदामभिः इदं विष्णुर्विचक्रमे त्रेधा निदते पदं समूढमस्य पाकं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णो कर्माणि पश्यत गतो व्रतानि पस्पसे इन्द्रस्य युज्जस्सका तद्विष्णो परमं पदकं सदा पश्यन्ति सूरयः दिवीव चक्षुरा ततं तद्विप्रासो विपन्यवो जागृवागं सस्समिन्धते विष्णोर्यत्परमं पदं भद्रं कर्णे विशृणुयाम देवाः भद्रं पश्येमाक्षभिर्गजत्राः स्थिरे रङ्गे स्तुष्टभागं सस्तनूभिर्विषेम देवहितं यदायुः शतमिन्नु शरदोऽन्ति देवा यत्राणश्चक्राजरसन्तनूनाम् पुत्रासो यत्र पितरो भवन्ति मानो मध्यारेर्शतायुर्गन्तोः अदितिर्जोरदितिरन्तरिक्षमदितिर्माता सपिता सपुत्रः विश्वे देवादितिः पञ्चजनादितिर्जातमदितिर्जनित्वं यत्पुण्यं नक्षत्रं तद्भट्कुर्वेतोपव्युषं यदा वै सूर्योदयते अधनक्षत्रं नयते यावत् तत्र सूर्यो गच्छेत् यत्र च गण्यं पश्येत् तावत् कुर्वेत् कार्ये स्यात् पुण्याः योगकृते
श्री श्रीनिवास स्वामिनः वैवाहिक महोत्सवकर्मणि अस्मिन् दिने क्रियमाण सर्वकर्मसु स्तण्डिलपरिधिपरिस्तरणादि सर्वोपकरण द्रव्यशुद्ध्यर्थं सर्वत्र प्रोक्षणार्थं क्रियमाण पुण्याः भगवते जनकर्मणि पुण्याहं भवन्तो ब्रुवन्तु पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो ब्रुवन्तु पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो ब्रुवन्तु पुण्याहं कर्मणोऽस्तु स्वस्ति न इन्द्रो वृद्रस्रवः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ओं भूः श्री श्रीनिवास स्वामिनः वैवाहिक महोत्सवकर्मणि अस्मिन् दिने क्रियमाण समस्तकर्मसु सर्वोपकरण द्रव्यशुद्ध्यर्थं सर्वत्र प्रोक्षणार्थं क्रियमाण पुण्याः भगवद्यजनकर्मणि स्वस्तिं भवन्तो ब्रुवन्तु कर्मणि स्वस्ते स्वस्तिं भवन्तो ब्रुवन्तु कर्मणि स्वस्ते स्वस्तिं भवन्तो ब्रुवन्तु कर्मणि स्वस्ते वृद्ध्यास्म हव्यैर्नमसोपसद्या मित्रं देवं मित्रधीयन्नो अस्तु अनुराधान् हविषा वर्धयन्तः शतञ्जीवेम शरदस्सवीराः ओं भूः श्री श्रीनिवास स्वामिनः वैवाहिक महोत्सवकर्मणि अस्मिन् दिने क्रियमाण समस्तकर्मसु सर्वोपकरण द्रव्यशुद्ध्यर्थं कर्माभ्युदयार्थं सर्वत्र प्रोक्षणार्थं क्रियमाण पुण्याः भगवद्यजनकर्मणि अर्धिं भवन्तो ब्रुवन्तु कर्मरुध्यताम् अर्धिं भवन्तो ब्रुवन्तु कर्मरुध्यताम् अर्धिं भवन्तो ब्रुवन्तु कर्मरुध्यताम् वृद्धिः समृद्धिः पुण्याः समृद्धिः आपोहिष्टामयो भुवस्तानभूर्जे ददातना महीरणाय चक्षसे योऽवस्तिपतमोरसस्तस्य भाजयते हनः उशतीर्व मासरवः तस्मा अरङ्गमामवो यस्य क्षया युजिन्वदा आपो जनयताचनः ॐ पवमानस्वर्जनः पवित्रेण विदर्शने देवजनाः पुनन्तमनबोधयाः पुनन्त विश्व आगवः जातवेद पवित्रवत् पवित्रेण पुनहिमा शुक्रेण देवदीद्यत् अग्ने कृत्वा क्रतो गुंडणो यत्ते पवित्रमर्चिषे अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवपिता पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनते देव्यागात् यस्यै बह्वीस्तनुवो वितपृष्टाः यामदन्तः सधमाद्येषु वयग्गश्यामपतयोर्गीणाम् वैश्वानरो रश्मिभिर्मापनातो वातः प्राणेनेश्वरो मयो भूः द्यावा पृथिवी पयसा पयोभिरतावरियज्ञे मा प्रणिताम् बृहद्भिः सवितस्तुर्भिः वर्षिष्ठैर्देवमन्वभिः अग्नैरक्षैः पुनहिमा येन देवा अपनता येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येते ऋषभिः संवृतकं रसं सर्वकं सपूतमश्नाते श्वतितं मातरिश्वना पावमानीर्यो अध्येते ऋषभिः संवृतकं रसं तस्मै सरस्वते दुहे क्षीरकं सर्पिर्मदोदकं पावमानी स्वस्तिगणैः सदुगाहि पयस्वते ऋषभिः संवृतो रसः ब्राह्मणे संवृतकं हितं पावमानीर्दिशन्तु नः इमं लोकमधो अमं कामान् समद्धयन्तु नः देवीर्देवे समाभृताः पावमानी स्वस्तिगणैः सुदगाहि कृतश्रुतः ऋषभिः संवृतो रसः ब्राह्मणे संवृतकं हितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मां प्राजापत्यं पवित्रं शतोद्यामकं हिरण्मयं तेन ब्रह्मविदो भयं पूतं ब्रह्म पुनीमहेन्द्रस्सुरीते सह मा पुनातो सोमस्वस्यावरणः समीक्षा यमो राजा प्रवुणापि पुनातमा जातवेदां मोज्जयन्त्या पुनातो तच्छं योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातो भेषजं शन्नो अस्तु द्विपदे शं चतुष्पदे ओं शान्तिः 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 प्राच्यां दिशि देवार्पितो मार्जयन्तां दक्षिणायां दिशि मासा पितरो मार्जयन्तां प्रत्येच्छां दिशगृहपसवो मार्जयन्ताम् उदयेच्छां दिस्यापवोषतयो वनस्पतयो मार्जयन्ताम् ऊर्ध्वायां दिशग्नत्संवत्सरो यज्ञपतिर्मार्जयन्ताम् अधोदरादरे नागेभ्यो मार्जयन्ताम् अनोरणीयान् महतो महीयान् आत्मा गुहायान् निहतोऽस्य जन्तोः तमक्रतं पश्यति वीतशोकोद्धातप्रसादान् महिमानमेषम्
सप्त प्राणा प्रभवन्ति तस्मात् सप्तार्चिष समिदः सप्त जिह्वा सप्त इमे लोका येषु चरन्ति प्राणा गुहाशया निहिता सप्त सप्ता अतः समुद्रा गिरयश्च सर्वेऽस्मात् सिन्धन्ते सिन्धवः सर्वरूपाः अतश्च विश्वावोषधयोरशाश्च येनेश भूताश्चित्यन्तरात्मा ब्रह्मा देवानां पदवे कवीनां ऋषिर्विप्राणां महिषो मृगाणां शेनो गृध्रानागस्वतिर्वरानागः सोमः पवित्रमत्येतिरेभन् अजामेकां लोहितशक्लकृष्णां भक्तिं प्रजां जनयन्तीकं स्वरूपां वरुणाय नमः विश्वक्सेनाय नमः पुनः पाद्यर्गाचमनीयं समर्पयामि वरुणाय नमः विश्वक्सेनाय नमः यथासकं यथास्थानं प्रतिष्ठापयामि मोहनार्दं क्षेमाय पुनरागमनाय च
शरणं प्रपद्ये स्वस्य संवादे स्वभयन्नो अस्तु ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं शुभगं शुभम्
उपासनाग्निमुखे आकार कर्म करिष्ये एतोन्विन्द्रमित्यज्ञालयं प्रोक्ष एतोन्विन्द्रं स्तवाम शुद्धं शुद्धेन साम्ना शुद्धैरुग्धैर्वा वृद्धांसं शुद्ध आसेर्वा अन्ममत्तो इंद्रशुद्धो न आगः शुद्ध शुद्ध हिरुतिभिः शुद्धो रगिं निता रगे शुद्धो ममद्दि सोम्यः इंद्रशुद्धो हिनो रगिं शुद्धो रत्नानि दाशसे शुद्धो वृत्राणि जग्नसे शुद्धो वाजं शिशाससे स्तण्डिले भूमिमावाहयामि मयि देवाद्रविणमागजन्तां मय्या शेरस्तमयि देवहूतिः दैव्या होतारा वनचन्त पूर्वे रष्टास्याम ये नवमानिकां कथमच्छनाहं विश्वे देवासोऽधिवोचतामि उद्धन्यमानमस्या अमेद्यमपपाप्मानं यजमानः हन्तो जातवेदो भुवनस्येत्यरणिं गृहीत्वा ओम जातवेदो भुवनस्सरेतैः सञ्च तपसो यज्जनिष्यते अग्निमश्वत्थादतिहव्यवहवं शलीगर्भाजन्यन्योमयो घृतप्रतीको घृतयोनिरग्नि घृतैः समिद्धो घृतमस्यान्नं घृतप्रशस्वा सरितो वहन्ते घृतं पिबञ्च यजा यक्षिदेवान् आयुर्धा अग्ने अभिशोषशानो घृतप्रतीको घृतयोनिरेधे घृतं पीत्वा मधुचारगव्यं पितेव पत्रमभिरक्षतादिमम् अग्न आयाहि वितगे गृणानो हव्यदातगे निहोदा जत्सि परेशे अदितेन मन्यस्वा अनुमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसवितप्रसवा ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विषयमतः वेन आवह सौबुद्धिगा उपमासविष्टा शतश्च गौनमशतस्य व्यवः ओं भूर्भुवस्वः ब्रह्माणमावाहयामि प्रजापतिमावाहयामि पितामहमावाहयामि हिरण्यगर्भमावाहयामि ब्रह्मणे नमः ओं सोमो धेनुकं सोमो अर्वन्तमाशकं सोमो वीरं कर्मण्यं ददातो साधन्यं विदद्यकं स वेगं पितुश्रवणं यो ददास तस्मै ओं भूर्भुवस्वः सोममावाहयामि यज्ञाङ्गमावाहयामि इन्दुमावाहयामि चन्द्रमावाहयामि ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्धयत्वं नाकस्य पृष्ठे यजमानो अस्तु सप्तर्षीनाकं सुकृतां यत्र लोकस्तत्रेमं यज्ञं यजमानं च देहि ओं प्रोक्ष सोमन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्धयत्वं नाकस्य पृष्ठे यजमानो अस्तु सप्तर्षीनाकं सुकृतां यत्र लोकस्तत्रेमं यज्ञं यजमानं च देहि ओं प्रोक्ष पात्रादावामादाय कृष्णो स्या करेष्टो अग्निगे एत्वा स्वाहा स्वाहा बर्हिरसे सृग्भस्त्वा स्वाहा दिवे त्वा अंतरिक्षायत्वा पृथिव्ये त्वा पोषायत्वा विष्णोस्तोपोसेति प्राच्यां दक्षिणतो विष्णोस्तोपोसे उत्तरतो विष्णोस्तोपोसे पश्चिमतः सोदत्तां देवेभ्यो विष्णोस्तोपोसे ओं विष्णुमावाहयामि ओं महाविष्णुमावाहयामि ओं सदा विष्णुमावाहयामि ओं व्यापि नारायणमावाहयामि श्रुतासे घृतासे द्रवासे धरुणासे वानस्पत्योसे देवेभ्य सुन्दस्वा अनया पृथिव्यापो गृहीष्यामि ओं ब्रह्मणः प्रणीष्यामि यजमानवाचं यच्च प्रणयज्ञं देवतावर्धयत्वं सप्तर्षीनाकं सुकृतां यत्र लोकस्तत्रेमं यज्ञं यजमानं च देहि ओं प्रणययज्ञं देवतावर्धयत्वं नाकस्य पृष्ठे यजमानो अस्तु सप्तर्षीनाकं सुकृतां यत्र लोकस्तत्रेमं यज्ञं यजमानं च देहि ओं प्रणय को वप्रणयतो स वप्रणयत्वापो देवी प्रणयान यज्ञकं सकं साधयन्तनः व्रतं विहरामि करं विहरामि दक्षिण प्रणितौ ब्राह्मण तीर्देन ओं प्रजापतिमावाहयामि इंद्रमावाहयामि अग्निमावाहयामि सोममावाहयामि उत्तर प्रणितौ दैवेन तीर्देन अग्निमावाहयामि सोममावाहयामि अग्निशोमावाहयामि प्रजापतिमावाहयामि ब्रह्माणमावाहयामि इंद्रमावाहयामि वसूनावाहयामि मरुतावाहयामि रुद्राणावाहयामि अपौपस्पृश्य ओं श्री विष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनामावाहयामि पूषाणमावाहयामि अक्षमावाहयामि
कक्षदैवत सोमवाहयामि औपासनयज्ञमावाहयामि यज्ञदेवतश्वान् देवानावाहयामि ओं सर्वदेवानावाहयामि आज्यपात्रे प्रजापतये जुष्टं निर्वपामि इंद्राय जुष्टं निर्वपामि अग्नये जुष्टं निर्वपामि सोमाय जुष्टं निर्वपामि अग्नये जुष्टं निर्वपामि सोमाय जुष्टं निर्वपामि अग्निशोमाभ्यागं जुष्टं निर्वपामि प्रजापतये जुष्टं निर्वपामि ब्रह्मणे जुष्टं निर्वपामि इंद्राय जुष्टं निर्वपामि वसुभ्यो जुष्टं निर्वपामि मरुद्भ्यो जुष्टं निर्वपामि रुद्रेभ्यो जुष्टं निर्वपामि अपोपस्पृश्या ओं श्री विष्णवे जुष्टं निर्वपामि बृहस्पतये जुष्टं निर्वपामि मित्राय जुष्टं निर्वपामि वरुणाय जुष्टं निर्वपामि आदित्येभ्यो जुष्टं निर्वपामि अश्विभ्यां जुष्टं निर्वपामि पोष्णे जुष्टं निर्वपामि कक्षाय जुष्टं निर्वपामि कक्षदेव सोमाय जुष्टं निर्वपामि औपासनयज्ञाय जुष्टं निर्वपामि यज्ञदेवतविश्वेभ्यो देवेभ्यो जुष्टं निर्वपामि सर्वदेवेभ्यो जुष्टं निर्वपामि आज्यं तृप्यतिस्रगामि चरुं तृप्यतिस्रगामि अग्नेर्ज्योतिरसि समिदसि स्वाहा चित्पति स्वाहा पुनात् पच्छिद्रेण पवित्रेण वसो सूर्यसरश्मिभिः स्वाहा वाक्पति स्वाहा पुनात् पच्छिद्रेण पवित्रेण वसो सूर्यसरश्मिभिः स्वाहा देवस्वा सविता पुनात् पच्छिद्रेण पवित्रेण वसो सूर्यसरश्मिभिः स्वाहा करसम्पूर्णावासयो गृहीत्वा मूलाग्राभ्यां कृतज्ञस्पर्शयित्वा ओम इंद्राय नमः ओम अग्नये नमः ओम वायुवे नमः ओम ईशानाय नमः ओम अग्नये नमः ओम जातवेदसे नमः ओम सहौजसे नमः ओम अजिराप्रभवे नमः ओम नर्याधसे नमः ओम पंक्तिराधसे नमः ओम विसर्पिने नमः ओम अग्निपुरुषाय नमः अदिते नमन्यस्वा नमते नमन्यस्वा सरस्वते नमन्यस्वा देवसवितप्रसवा ओम अयंत इद्म आत्मा जातवेदस्ते नेद्यस्व वर्धस्व चेद्वर्धगचास्मान् प्रजगा पशुभिः ब्रह्मवर्चसे नान्नाज्ञेन समेदगा अस्मिन्नाघार कर्मणि ब्रह्मन् सोममिद्ममाधास्ते आधस्वा समेदग स्वाहा वायव्यादाग्नेयान्तं प्रजापतये स्वाहा नैऋत्यादेशानान्तम् इन्द्राय स्वाहा अग्नये स्वाहा सोमाय स्वाहा अग्नये स्वाहा सोमाय स्वाहा अग्निशोमाभ्यागं स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इंद्राय स्वाहा वसुभ्यः स्वाहा मरुद्भ्यः स्वाहा रुद्रेभ्यः स्वाहा अपौपस्पृश्या ओं श्री विष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्यः स्वाहा अश्विभ्यां स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षदेवत सोमाय स्वाहा औपासनयज्ञाय स्वाहा यज्ञदेवतश्वेभ्यो देवेभ्यः स्वाहा सर्वदेवेभ्यः स्वाहा द्रव्याभिगार्या चर्गं सावित्राद्विर्गृहीत्वा पुनरभिगार्या ओं भूस्वाहा ओं भुवस्वाहा ओं स्वस्वाहा ओं भूर्भुवस्वस्वाहा अदितेन्वमग्गस्ताः अनुमतेन्वमग्गस्ताः सरस्वतेन्वमग्गस्ताः देवसविता प्रासावेः अस्य देवदेवस्य भगवतो नारायणश श्री श्रीनिवास स्वामिनः वैवाहिक महोत्सवकर्मणि औपासनाग्निमुखे आघारान्ते स्वरमन्त्रतन्त्र श्रुतिविपर्यास योनातिरिक्त सर्वदोष प्रायश्चित्तार्थम् अतो देवादिषड्वैष्णवाहुतिर्होष्ये अदितेन मन्यस्वा अनुमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसवितप्रसवा ओं मतो देव अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधाम विस्वाहा इदं विष्णुर्विचक्रमे त्रयदानिदते समूढमस्य पाकं सरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णो कर्माणि पश्यति गतो व्रतानि पस्पसे इन्द्रस्य युज्यः सखा स्वाहा तद्विष्णो परमं पदकं सदा पश्यन्ति सुरगः दिवीव चक्षुरादतग्ग स्वाहा तद्विप्रासो विपन्यवो जाग्रवागं सस्समिन्धते विष्णोर्यत्परमं पदग्ग स्वाहा ओं भूस्वाहा ओं भुवस्वाहा वगुं सवस्वाहा ओं भूर्भुवस्वस्वाहा अदितेन्वमग्गस्ताः अनुमतेन्वमग्गस्ताः सरस्वतेन्वमग्गस्ताः देवसविता प्रासावेः దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి
తీసి పువ్వులీయరే దేవుడు దేవియునది తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే కన్నుల నిద్దురదేరా గక్కన మేలుకొని ఉన్నతి మొకాలు చూచేరొకరొకరు కన్నుల నిద్దురదీరా గక్కన మేలుకొని ఉన్నతి ముఖాలు చూచేరొకరొకరు పన్నీరందియరే పావడలు నందియరే పన్నీరందియరే పావడలు నందియరే గన్నర కాళాంజి దగ్గర బట్టరే దేవుడు దేవియునది తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే నగవులు నగుకొంటా నంటున లేచి కూచుండి ఒగి కురులు దిద్దేరు ఒకరొకరు నగవులు నగుకుంటా నంటున లేచి కూచుండి పొగి కురులు దిద్దేరు ఒకరొకరు తగనత్తాలు చూపరి అతితో బాగాలీయరే తగనత్తాలు చూపరి తదా పంకజం చక్రం బిభ్రతందిరావసుమతీం శంశోభిః పార్శ్వద్వయం కేయూరాంగదహార కుండలధరం దీప్తం విశ్వధరం విభం సుచక్ర శంకం కటివరద హస్తం స్వర్ణాంబరం రత్నకిరీటమకర కుండలధరం సువక్ష విలసత్ శ్రీవత్స చిక్నం భజే ప్రలంబ సూత్రోజ్వలమాల్య భూషణం నమామ్యహం శ్రీవేంకటశైలనాయకం నారాయణం సకమలం సకలామరేంద్రం వైఖానసం మమ గురుం నిగమాగమేంద్రం భగవత్రికశ్యప మరీచి ముఖాన్ మునీంద్రాన్ సర్వానహం కులగురుం ప్రణమామి మూర్ధ్నా అత భగవతో మహాపురుషస్య శ్రీమదాది నారాయణస్య అచింత్య పరిమిత శక్త్యా భ్రియమాణస్య మహాజలోకస్య మధ్యే పరిభ్రమమాణానాం అనేక కోటి బ్రహ్మాండానామేకతమే పృథివ్యప్తేజో వాయవ్యాకాశహంకార మహద వ్యక్తాఖ్య సప్తావరణైరావృతే అస్మిన్ మహతి బ్రహ్మాండే ఆధారశక్తి శ్రీవరాహ కూర్మానంత అష్టదిగ్గజోపరి ప్రతిష్ఠితానాం అతల బితల సతల తలాతల రసాతల మహాతల పాతాలాఖ్య సప్తలోకానాం ఊర్ధ్వభాగే భూలోకే భువర్లోక సవర్లోక మహర్లోక జనోలోక తపోలోక సత్యలోకాఖ్య షల్లోకానాం అధోభాగే మహానాళాయమానస్య ఫణిరాజస్య శేషస్య సహస్రఫనామని మండలమండితే ఐరావత పుండరీక వామన కుముదాంజన పుష్పదంత సార్వభౌమ సుప్రతీకాఖ్య అష్టాదిగ్దంతి శుండాదండోత్తంబితే అమరావతీత్యష్టదేవ పరివిరాజితే ఇంద్రాగ్నియమనిరృతివర్ణవాయ్ కుబేరేశానాఖ్య అష్టలోకపాలక పరిపాలితే లోకాలోకాచలబలగితే లవనేక్షుసరాశర్పిత క్షీర శుద్ధోదకాఖ్య సప్తార్ణవ పరివృతే జంబో ప్లక్షాది సప్తద్వీపదీపితే మహేంద్రాది సప్తకులపర్వత విరాజితే భారత కింపురుషిత్యాది నవవర్షాణాం మధ్యే
भरतवर्षे इन्द्रकशेरित्यादि नवखण्डानां मध्ये भरतखण्डे महासरोरुहाकार 50 कोटियोजन विस्तीर्ण भूमण्डले लक्षयोजन विस्तीर्ण जम्बोद्वीपे दण्डकारण्ये प्रजापति क्षेत्रे कर्म भूमौ अवंती कुरुक्षेत्रादि समभूमध्यरेखाया पूर्वदिग्भागे श्री आदिवराह क्षेत्रे श्री वेंकटाचले कृष्णा कावेर्योः मध्यप्रदेशे समस्त देवता सन्निधौ श्री श्रीनिवास स्वामी दिव्य सन्निधौ दश पूर्वेशां दशापरेशां मद्वंशानां मातृवंशानां सर्वेषां पितॄणां नरकादुत्तीर्य आमोद प्रमोद सम्मोद वैकुण्ठाख्य लोकेशो सालोक्य सामीप्य सारूप्य सायुज्यमिति चतुर्विध मोक्षफल सिद्ध्यर्थं श्री लक्ष्मी नारायण प्रीत्यर्थं आधार विष्णु तत्वकल्पः कोटि चातुर्लक्ष प्रमाणादेः दिव्य वैदिक विद्यानेन भगवान् विखनो मुनीन्द्र प्रणीता श्री वैखानस दिव्य भगवच्छास्त्रोक्त मार्गेण वेदोक्त मार्गेण त्रिगुणीकृत अग्निष्टोमत्राप्तोर्गाम शांतपन वाजपेय पौंडरेक अश्वमेधादि शतक्रत पुण्यबलावाप्त्यर्थं षोडश महादानांतर्गत कन्यादानमहं कारयिष्ये। अस्य श्रीमदादि नारायणस्य अनेक कोटि ब्रह्मांड नायकस्य अनंत कल्याण गुणगण गांभीर्यस्य दिव्यांगल विग्रहस्य सुदर्शन पांचजन्य नंदक कौमोदकी सारंग दिव्य पंचायुधालंकृत कोटि सूर्य समप्रकाशस्य श्रीमतो वैकुंठनायकस्य श्रीमद्वैखानस भगवच्छास्त्रोक्त मार्गेण आंगीरस परस्पत्य भारद्वाज त्रयार्षेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य पंचविध व्यूह भेदेन प्रवर्तमानस्य परव्यूह विभव अंतर्गामी अर्चावतार रूपकस्य श्री महाविष्णोः परब्रह्मणो नप्त्रे आंगीरस परस्पत्य भारद्वाज त्रयार्षेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारणभूतस्य मूल प्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रय स्वकर्मणोप्यादि वशात् उत्पत्ति स्थिति लय कारणस्य श्री महाविष्णोः परवासुदेव शर्मण पौत्रायाम् आंगीरस परस्पत्य भारद्वाज त्रयार्षेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवता निकुट मकुट मणिकिरण विजृंभित पादारविन्दस्य अर्चावतार भगवत प्रद्युम्नावतारकस्य श्री महाविष्णोः आदिनारायण शर्मण पुत्रायाम् आंगीरस परस्पत्य भारद्वाज त्रयार्षेय प्रवरान्वित भारद्वाज गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटकटक केयूरहार दिव्याभरण भूषिताय श्रीवत्सांकित वक्षस्काय कौस्तुभालंकृताय दिव्य माल्योपेत शोभिताय दिव्य पीतांबरधराय प्रपन्न पारिजाताय स्वर्ण गरुड वाहनारूढ़ाय निजावताराय अचिंत्याद्भुत नित्य यौवन स्वभाव लावण्य तेजो दिव्य रूपकाय अखिल शाखाध्यायिनो अखिल लोक पवित्र रूपाय श्रवण नक्षत्रे मकर राशौ जाताय श्री श्रीनिवास स्वामी परब्रह्मणे वराय ऋग्यजुस्सामधर्मणज्ञसूत्रोद्भवस्य चतुर्वेद शाखाध्यायिनीं भार्गवचवनाप्नुवान् और्ववैदल पंचार्षेय प्रवरान्वित भार्गवस गोत्रोद्भवें सर्वालंकारवतीं सकल सुरांगना संसेवित पादारविन्दां श्री महाविष्णोः वक्षस्थल निवासिनीं आनंद गुणात्मिकां मूल प्रकृति रूपां भृगो संकल्पतनगां उत्तर फल्गुनी नक्षत्रे कन्या राशौ जातां अयोनिजां श्रीदेवी नाम्नीं इमां कन्यां वृणीमहे दास्यामि। ऋग्यजुस्सामधर्मणज्ञसूत्रोद्भवस्य चतुर्वेद शाखाध्यायिनीं काश्यपावत्सारणैर्ध्रुवत्रयार्षेय प्रवरान्वित काश्यपसगोत्रोद्भवें सर्वालंकारवतीं सकल सुरांगना संसेवित पादारविन्दां श्री महाविष्णोः अत्यंत मनोहरीं अत्यंत सौंदर्यवतीं बहुश्यामलांगीं कश्यप संकल्पतनगां रेवती नक्षत्रे मीनराशौ जातां अयोनिजां
భూదేవి నామ్నీం ఇమాం కన్యాం వృణీమహే దాస్యామి. కన్యాదాన ముహూర్తస్సు ముహూర్తోస్మితి భవంతో మహాంతో గృహంతో కన్యాం కనక సంపన్నాం కనకాభరణైర్యుతాం దాస్యామి విష్ణవే తుభ్యం బ్రహ్మలోక జిగీషగా. కన్యాం సలంకృతాం సాధ్వీం సుశీలాయ సువేదసే ప్రగతోహం ప్రయచ్చామి ధర్మకామార్థ సిద్ధగే. విశ్వంభరా సర్వభూతా సాక్షిణ్యా సర్వా దేవతా ఇమాం కన్యాం ప్రదాస్యామి ప్రీణాత కమలాపతేః.
ఓం ప్రజాపతిः సమగం రాజానమసృజత తంత్రగో వేద అన్వసృజ్యంత తాన్ హస్తే కురత అతః సీతా సావిత్రే మాంగళ్యం తంతునానేన లోకరక్షక హేతునాం కంఠే బధ్నామి శుభగే రక్షంతు శరదాం శతం శ్రీదేవ్యై నమః మాంగళ్యధారణం కరోమి. ఓం ప్రజాపతిः సోమం రాజానమసృజత తంత్రయో వేద అన్వసృజ్యంత తాన్ హస్తే కురత సీతా సావిత్రే మాంగళ్యం తంతునానేన లోకరక్షక హేతునాం కంఠే బధ్నామి శుభగే రక్షంతు శరదాం శతం భూదేవ్యై నమః మాంగళ్యధారణం కరోమి. మాంగళ్యధారణ ముహూర్తస్సు ముహూర్తోస్మితే భవంతో మహాంతో న గృహ్ణంతో సుముహూర్తోస్తు సుప్రతిష్ఠితమస్తు. లక్ష్మీ నారాయణ యోగము ఎట్టుగూడె బెండ్లి యోగమిద్దరికీ నీ వేళ అట్టే లక్ష్మీ నారాయణ యోగము అట్టే లక్ష్మీ నారాయణ యోగము. కమలవాసి నీవు కమలాక్షుడవు పొలతికి నీకు గూడె పొందనాలు. నెలత కమలవాసి నీవు కమలాక్షుడవు పొలతికి నీకు గూడె పొందనాలు. వలుద చక్రవాకాలు వనిత కుచాలు వలుద చక్రవాకాలు వనిత కుచాలు నీవు చక్రాయుధుడవిద్దరికీ తగును. ఎట్టుగూడె బెండ్లి యోగమిద్దరికీ నీ వేళ అట్టే లక్ష్మీ నారాయణ యోగము అట్టే లక్ష్మీ నారాయణ యోగము. తరుణి నీలకుంతల తగు నీలవర్ణుడవు సరుసమీకే తగు సంబంధము. తరుణి నీలకుంతల తగు నీలవర్ణుడవు సరుసమీకే తగు సంబంధము. నిరతి హేమవర్ణాకి నీవు పీతాంబరుడవు నిరతి హేమవర్ణాకి నీవు పీతాంబరుడవు సరవి నిద్దరికొక్క జాతీయము.
औपासनाग्निमुखे लाजहोमं करिष्ये अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितप्रसवा इमान् लाजानामित्यभिगार्य ओम इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवननान् स्तदग्निरनुमन्यताम् यन्नार्यवब्रोते अग्निलाजानावन्ते दीर्घायुरस्तु मे पतरे धन्ताम् स्नातयो मम स्वाहा ओम इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवननान् स्तदग्निरनुमन्यताम् यन्नार्यवब्रोते अग्नौ लाजानावपन्ते दीर्घायुरस्तु मे पतिरे धन्ताम् ज्ञातयो मम स्वाहा ओम इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवननान् स्तदग्निरनुमन्यताम् यन्नार्यवब्रोते अग्नौ लाजानावपन्ते दीर्घायुरस्तु मे पतिरे धन्ताम् ज्ञातयो मम स्वाहा ओम भूस्वाहा ओम भवस्वाहा ओम सवस्वाहा ओम भूर्भुवस्वस्वाहा अदितेन्वमग्गस्ताः अनुमतेन्वमग्गस्ताः सरस्वतेन्वमग्गस्ताः देवसविता प्रासावेः अस्य देवदेवस्य भवतो नारागणेश श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्मणि औपासनाग्निमुखे लाजहोमान्ते स्वरमन्त्रतन्त्र श्रुतिविपर्याच न्यूनातिरिक्त सर्वदोष प्रायश्चित्तार्थम् अतो देवादिषड्वैष्णवाहुतिर्होष्ये अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितप्रसवा ओं अतो देवा अवन्तु नो गतो विष्णुर्विचक्रमे पृथिव्या सप्तदाम विस्वाहा इदं विष्णुर्विचक्रमे त्रेधानदते पदं समोढमस्य भागं सुरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णो कर्माणि पश्यतगतो व्रतानि पस्पसे इन्द्रस्य युज्यः सखा स्वाहा तद्विष्णो परमं पदकं सदा पश्यन्ति सूरयः दिवीव चक्षुरादतग्ग स्वाहा तद्विप्रासो विपन्यवोजाग्रवागं सत्समिन्धते विष्णोर्यत्परमं पदग्ग स्वाहा ओं भूस्वाहा ओं भुवस्वाहा ओं सवस्वाहा ओं भूर्भुवस्वस्वाहा अदितेन्वमग्गस्ताः अनुमतेन्वमग्गस्ताः सरस्वतेन्वमग्गस्ताः देवसविता प्रासावेः अस्य देवदेवस्य भगवतो नारायणगणेश श्री श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्मणि औपासनाग्निमुखे तत्कर्मसाद्गुण्यार्थम् उपरिष्टात् अन्तहोमं करिष्ये अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितप्रसवा यतस्य कर्मणोत्यरेरचं यद्वान् विनमहाकरम् अग्निष्टत्विष्टकृत् विद्वान् सर्वज्ञस्विष्टकं सुहतं करोति मे स्वाहा अग्निगे स्विष्टकृते सुहतो हुताहुतीनां कामानागं समर्दित्रे स्वाहा अग्निगे स्वाहा अग्निगे एन्नादागे स्वाहा अग्निगेन्नपतगे स्वाहा प्रजापतये स्वाहा इंद्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वाभ्यो देवताभ्यः स्वाहा सर्वत्रैवादिष्टकं सर्वत्रैवानादिष्टं देवतममुष्मे स्वाहा अग्निगे स्विष्टकृते स्वाहा वास्तुपते नमो वास्तुपतये स्वाहा यन्म आत्मनो मिन्दाभूदग्निस्तत्मनराः जातवेदामचर्षणि स्वाहा पुनरग्निश्चक्षुरदात् पुनरिन्द्रो बृहस्पतिः पुनर्मे अश्विनायनं चक्षुरादत्तमक्षौ स्वाहा इष्टेभ्यः स्वाहा वषडनिष्ठेभ्यः स्वाहा भेषजं दुरिश्चै स्वाहा निष्कृत्यै स्वाहा दौराध्यै स्वाहा देवीभ्यः स्वाहा तनुभ्यः स्वाहा वृद्ध्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा येधो से दिशिमहि स्वाहा समिदसे तेजोसे तेजोमयि देहि स्वाहा यमस्य धीमहि मृत्योर्मे पाहि स्वाहा सूर्यस्य धीमहि चक्षुर्मे पाहि स्वाहा सोमस्य धीमहि चित्तं मे पाहि स्वाहा वायोर्धीमहि प्राणान्मे पाहि स्वाहा ब्रह्मणोर्धीमहि बुद्धिर्मे पाहि स्वाहा सप्तते अग्ने समितः सप्तजिह्वा सप्तऋषयः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्वा यजन्ते सप्तयोनिरापृणस्वाकृतेन स्वाहा
अग्निर्भुक्तः स्वाहा वेदिर्भुक्तः स्वाहा द्योर्भुक्तः स्वाहा पृथिवीर्भुक्तः स्वाहा ओषधि वनस्पतिगन्धर्वाक्षरश्चैव भुक्तः स्वाहा समङ्क्तां परिहरविषावृतेन अग्निजीर्णः स्वाहा वेदिर्जन्यः स्वाहा द्योर्जन्यः स्वाहा पृथिवीजन्यः स्वाहा ओषधि वनस्पतिगन्धर्वाक्षरश्चैव जन्यः स्वाहा समङ्क्तां परिहरविषावृतेन समादित्यैर्वसुभिसमृद्भिः पूर्णाहुति उत्तमान्ते आद्यशेषम् इन्द्राय जुहोमि स्वाहा आद्यशेषम् इन्द्राय जुहोमि स्वाहा पूर्णाहुति मुहूर्तस्मुहूर्तोस्पते भवन्तो महान्तो न गृह्णन्तो अग्निस्तृप्यतो वेदिस्तृप्यतो द्यौस्तृप्यतो पृथिवीस्तृप्यतो ब्रह्माद्यास्तृप्यन्ताम् ओषधि वनस्पति गन्धर्वाप्सरश्चैव स्तृप्यन्ताम् अदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसविता प्रासावेः पवित्रमसि पवित्रं मे भूयात् स्वाहा पूर्णमसि पूर्णं मे भूयात् स्वाहा पश्चिमतः परिमपनग दक्षिणतः परिमपनग उत्तरतः परिमपनग पश्चिमतो विष्णो सदनमसे दक्षिणतो विष्णो सदनमसे उत्तरतो विष्णो सदनमसे प्राच्यां विष्णो सदनमसे ग्रन्थिं विश्रुत्य अग्निप्रोक्ष आप्यायन्तामापवोषधयो मरतां प्रशतयस्तदिवं गच्छ ततो नो नृष्टिमेरगः स्वाहा शुद्ध्यन्तां देवसदनकं शुद्ध्यन्तां देवसदनकं शुद्ध्यन्तां पितृसदनकं शुद्ध्यन्तां पितृसदनकं धूतिस्मातेति भस्ममालिप्य भूतिस्माते लभते नित्यं सर्वयज्ञकृतं भवेत् अग्निमारुतयो भूतिः आदित्यः सोमो नमः त्रयायुषं जमदग्ने कश्यपश्चत्रयायुषं यद्देवानां त्रयायुषं तन्मे अस्तु त्रयायुषं दीर्घायुत्वाय बलाय शताय शतं च वर्तसे त्रयायुषं पोहिष्ठामयो भुवस्तानवोर्जे ददातना महीरणाय चक्षसे योऽवस्तिवतमोरसस्तस्य बाधयते हनः ओम च मे स्वरश्च मे यज्ञोपचते नमश्च यत्ते न्यूनं तस्मै ते उपयत्ते तिर्कृतं तस्मै ते नमः बालकृतं वा चरितं वा सत्यहीनं वा पुष्पहीनं वा होत्रहीनं वा वशदर्धमाहरमुपाग्नये जातवेदसे भगवान् प्रज्वलित ओं नमः मंत्रहीनं क्रियाहीनं भक्तिहीनं हुताशना यथोतदन्तदेव परिपूर्णं तदस्तु ते प्रायश्चित्तानि शेषानि होम कर्मात्मकानि वै तानि शेषानि शेषानां कृष्ण स्मरणं पदं कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि ब्रह्मणे नमः सोमाय नमः पुनः पाद्यर्घ्याचमनीयं समर्पयामि ब्रह्मणे नमः सोमाय नमः यथासकं यथास्थानं प्रतिष्ठापयामि यज्ञेश्वराय नमः गुडोपहार निवेदयामि यज्ञेश्वराय नमः आद्यशेषं समर्पयामि तत्सब्रह्मार्पणमस्तु सर्वं श्री भोनीला समेत श्री श्रीनिवासार्पणमस्तु
పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పెట్టనే పెద్ద తురుము పెండ్లి కూతురు, నేడే పెట్టడు చీరలు గట్టే పెండ్లి. विना वेङ्कटेशं ननाथो ननाथः, सदा वेङ्कटेशं स्मरामि स्मरामि. हरे वेङ्कटेश प्रसीद प्रसीद, प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ.